ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः विनियोग। ओम अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्ति भ्रामरी बीजं सूर्यस्तत्वं सामवेदस्वरूपं महासरस्वती प्रीति अर्थे उत्तरचरित्र पाठे विनियोग ध्यानम्। घंटाशूलहलानि शंखमुशले चक्रं धनुः शायकम् हस्ताब्जैर्दधतीं धनान्तविलसत् शीतांशुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महापूर्वामत्र सरस्वती मनुभजे शुम्भादिदैत्यार्दिनीम्। ॐ क्लीं ऋषिरुवाच पुरा शुम्भ निशुभ्याभ्याम् असुराभ्यां शचीपते त्रैलोक्यं यज्ञभागाश्च ऋता मदबलाश्रयात् तावैव सूर्यतां तद्वत् अधिकारं तथेन्दवम् कौबरे मथ याम्यं च चक्राते वरुणस्य च तावैव पवनरुद्धिं च चक्रतुर्वह्नि कर्म च ततो देव विनिर्धूता राष्ट्रराज्या पराजिता हृताधिकारास्त्रिदशा स्ताभ्यां सर्वे निराकृता महासुराभ्यां तां देवीं स्मरन्ति अपराजितां तयास्माकं वरो दत्तौ यथा पत्सु स्मृताखिला भवतां नाशयिष्यामि तत्क्षणात् परमापद इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुः देवा ऊचु नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियता प्रणता स्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः। ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः। कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कूर्मो नमो नमः। नैऋत्ये भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः। अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः।
या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्ति देव्यै नमो नमः। चीतिरूपेण या कृत्स्नम् एतत् व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तुतासुरैः पूर्वमभीष्टसंशयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापद या साम्प्रतं चौद्धत दैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। ॐ ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुम् अभ्याययौ तो ये जानव्या नृपनन्दन साब्रवीत्तान् असुरान् शुभ्र भवद्भिर्स्तूयते प्रका शरीरकोशस्तश्चास्या समुद्भूता ब्रवीत्शवा समुद्भूता ब्रवीत् शिवा स्तोत्रं ममैतत् क्रियते शुम्भदैत्य निराकृते देवै समैते समरे निशुम्भेन पराजितै शरीरकोशात् तत्तस्या पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णा बुत्सापि पार्वती कालिकेति समाख्याता हिमाचल कृताश्रया ततो अंबिका परम रूपम बिभ्राणां सुमनोहरं ददर्श चंडो मुंडश्च मृत्यौ शुंभ निशुंभयो ताभ्यां शुंभाय चाख्याता अतीव सुमनोहरा काप्यास्ते श्री महाराज भासयन्ति हिमाचलम् नैव तादृक् क्वचित् रूपं दृष्टं केनचित् उत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर श्रीरत्नम् अतिचार्वङ्गी द्योतयन्ती दिशस्त्विषा सा तु तिष्ठन्ति सा तु तिष्ठति दैत्येन्द्र ताम्भवां द्रष्टुमर्हति यानि रत्नानि मणयो गजश्वानादि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भ्रान्ति ते गृहे।
ऐरावत समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चाय तथैवोच्चैः तथैव तथैव उच्चैश्रवाहयः विमानं हंससंयुक्तं तत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीत् वेधसोद्भूतम् निधिरेष महापद्म समानीतो धनेश्वरात् किञ्जल्कीनी ददौ चाब्धिर्मालाम् अम्लान पंकजां छत्रं ते वारुणं गेहे काञ्चनस्रावितिष्ठति तथायं स्यन्दनवरो यः पुरा अस्ति प्रजापते मृत्योरुत्क्रान्तिदा नाम शक्तिरीश त्वया हृता पाश सलीलराज्यस्य भ्रातुस्तव परिग्रहे निशुम्भ्य निशुम्भस्याब्धि जाताश्च समस्ता रत्नजातय वह्निरपि ददौ तुभ्यम् अग्निशौचे च वाससि एवं दैत्येन्द्र रत्नानि समस्तान्यावृतानि ते स्त्रीरत्नमेषां कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भ स तदा चण्डमुण्डयो प्रेषयामास सुग्रीवं दूतं दैव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनात् मम तथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु सा तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवी तां ततः प्राह लक्षणं मधुरा अया गिरा दूत उवाच दैवी दैत्येश्वरः शुम्भ स्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिल दैत्यारि स यदाह शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवावशानुगा यज्ञभागानहं सर्वान् उपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वशान्यशेषतः तथैव गजरत्नं च ऋत्वा देवेन्द्रवाहनं शिरोदमथनोद्भूतम् अश्वरत्नं ममामरे उच्चैश्रवसंज्ञं तत् प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं सा त्वम् अस्मानुपागच्छ यत् यतो रत्नभुजो वयं मां वा ममानुजं वापि निशुम्भं उरु विक्रमं भजत्वं चञ्चलापाङ्गी रत्नभूतासि वै यतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तः स्मिता जगौ दुर्गा भगवती भद्रा ययेदं धार्यते जगत् देव्यु उवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपति शुम्भो निशुम्भश्चापि तादृश किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदा गच्छत शुम्भोऽत्र निशुम्भो वा महासुर मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अविलिप्तासि मैवं त्वं देवी ब्रूहि ममाग्रत त्रैलोक्ये कः पुमांस्तिष्ठेत् अग्रे शुम्भ निशुम्भयो अन्येषामपि दैत्यानां सर्वे देवा न वै युधि तिष्ठन्ति सम्मुखे देवी
किं पुनः स्त्री त्वमेकिका। इन्द्राद्या सकला देवा स्तस्थुर्येषां न संयुगे। शुम्भादीनां कथं तेषां स्त्रीं प्रयास्यसि सम्मुखम्। सात्वं गच्छ मयैवोक्ता पार्श्वं शुम्भ निशुम्भयो। केशाकर्षण निर्धूत गौरवामागमिष्यसि। देव्युवाच एवमेतत् बली शुम्भो निशुम्भश्चातिवीर्यवान्। किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा। स त्वं गच्छ मयोक्तं ते यदैतत्सर्वमाद्रुत। तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु तत्। ओम इति श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये दिव्यादूत संवादो नाम पंचमोऽध्याय। श्री जगदम्बिकायै चरणार्पणमस्तु। हरि ओम तत्सत्, हरि ओम तत्सत्, हरि ओम तत्सत्। षष्ठोऽध्यायः ध्यानम्। ना ओम नागाद्वीश्वरविष्टरां फणिफणोत् कंसोरुरत्नावली भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वैघ्नश्वर भैरवाङ्कनिलया पद्मावतीं चिन्तये। ॐ ऋषिरुवाच इत्याकर्ण्य वचो दिव्या सदुतोमर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात्। तस्य दूतस्य तद्वाक्यम् आकर्ण्यासुरराट ततः। सक्रोधः प्राह दैत्यानाम् अधिपं धूम्रलोचनम्। हे धूम्रलोचनाशु त्वं स्वसैन्यपरिवारितः तमानाय बलाद्दुष्टां केशाकर्षणविह्वलां तत्र परित्राणदः कश्चित् यदि भूतिष्ठते पर। स हन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच ते ज्ञाप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचन वृतषष्ट्या सहस्राणाम् असुराणां द्रुतं ययौ। स दृष्ट्वा तां ततो देवीं तुहिनाचल संस्थितां जगादोच्चैर्प्रयाहीति मूलं शुम्भ निशुम्भयो। न चेत् प्रीत्याद्य भवति मद्भर्तारम् उपैष्यति। ततो बलात् नयाम्येष केशाकर्णविह्वलां। दिव्यु उवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलात् नयसि मामेवं ततः किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्ताम् असुरो धूम्रलोचन हुङ्कारेण इव तं भस्म चा सा चकाराम्बिका ततः। अथ क्रुद्धं महासैन्यम् असुराणां तथाम्बिका ववर्ष सायकैस्तीक्ष्णैस्तथा शक्तिपरश्वधैः। ततो धुत्सटः क्रोपात् कृत्वा नादं सुभैरवम् पपातासुरसेनायां सिंहो देव्या स्ववाहनः। कांश्चित् करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् स जगान् महासुरान्। केषाञ्चित् पाटयामास नखैकोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक्। विच्छिन्न बाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठात् अन्येषां दूतकेसरः। क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना। श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं क्षयितं कृत्स्नं देवी केसरिणा ततः। चुकोपदैत्याधिपतिः शुम्भ प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ। हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बुद्ध्वा वा
यदि वह संशयो युधि तदा शेषायुधैः सर्वैर् असुरैर्विनिहन्यताम्। तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रम् आगम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम्। ओम इति श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शुंभ निशुंभ सेनानी धूम्रलोचन वधो नाम षष्ठोऽध्यायः। अथ सप्तमोऽध्याय ध्यानम्। ओम ध्यायेयं रत्नपीठेषु ककलपठितं शृण्वतीं श्यामलांगीं न्यस्तैकाङ्घ्रीं सरोजे शशिकलधरां वल्लकी वल्लल्लकी वादयन्तीं कल्हाराबद्धमालां नियमितविलसत् चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालाम्। ओम ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता ययुरभ्युदतायुधा ददृशुस्ते ततो देवीम् ईषद्भासां व्यवस्थितां सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुम् उद्यमं चक्रुरुद्यता आकृष्टचापासि धरा तथान्ये तत्समीपगा ततः कोपं चकारोच्चैः अंबिका तानरीन् प्रति कोपेन चास्या वदनं मर्षिं वर्णम् अभूत्तदा भ्रुकुटीकुटिलात्तस्तस्या ललाटफलकाद्रुतं कालीकरालवदना विनिष्क्रान्तासि पाशिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपी चर्म परिधानां शुष्कमांसातिभैरवा अतिविस्तारवदना जिह्वा ललन भीषणा निमग्ना रक्तनयना नादापूरितदिग्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणाम् अभक्षयत तद्बलम् पार्ष्णिगाहाङ्कुशग्राहि योधघण्टा समन्विता समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगे रथं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यतिभैरवम् एकं जग्राह केशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यमूरसान्यमपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राह रुषा दर्शनैर्मथितान्यपि बलीनां तद्बलं सर्वम् असुराणां दुरात्मनां मम दार्भक्षयच्छान्यान् अन्यांश्चाताडयत् तथा असिना निहता केचित् खट्वाङ्गताडिता जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वम् असुराणां निपातितम् दृष्ट्वा चण्डो अभिदुद्राव तां कालीम् अतिभीषणां सरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः छादयामास चक्रैश्च मुण्डक्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि वीशमानानि तन्मुखं बभूर्यथार्कबिम्बानि स बहूनि घनोदरं ततो जहासातिरुषा भीमं भैरवनादिनि कालिकरालवक्त्रान्त दुर्दर्श दशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावत गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् अथ मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डं निपातितं तमप्यपातयद् भूमौ सा खड्गाभिः हतं रुषा
हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरम् शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहासम् इश्रमभ्येत्य चण्डिकां मया एवात्रुपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिरुवाच तावानितौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणीं ललितं चण्डिका वचः यस्मात् चण्डं च मुण्डं च गृहीत्वा त्वम् उपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि। ओम इति श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये चण्डमुण्ड वधो नाम सप्तमोऽध्याय। श्री जगदम्बिकायै चरणार्पणमस्तु। अथ अष्टमोऽध्यायः। ध्यानम्। ओम अरुणां करुणतराङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैरहमित्ये विभावयै भवानीम्। ॐ ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुले बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः ततः कोपपराधीन चेता शुम्भ प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानाम् आदिदेशः अद्य सर्वबलैर्दैत्या षडशीतिरुदायुधा कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृता कोटिवीर्याणि पञ्चाशत् असुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु ममाज्ञया कालकादौरदा मौर्या कालकेयास्तथासुरा युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इग्नात् सॉरी इत्याज्ञाप्यासुरपति इति आज्ञा अपि सुरपति शुंभो भैरव शासन निर्जगाम महासैन्य सहस्रैर् बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यम् अतिभीषणं जयास् सॉरी ज्यास्वनै पूरयामास धरणी गगनान्तरं ततः सिंहो महानादम् अतीव कृतवान् नृप घण्टास्वनेन तत्नादम् अंबिका चोपबृंहयत् धनुर्ज्या सिंहघण्टानां नादा पूरितदिग्मुखा निनादैर्भीषणे काली जिज्ञे विस्तारिणा जिज्ञे विस्तारितानना तं निनादम् उपश्रुत्य दैत्यसैन्यैश्चतुर्दिशं देवीं सिंहस्तथा काली सरोषै परिवारिताः एतस्मिन् अन्तरे भूप विनाशाय सुरद्विषां भवाया मरसिंहानाम् अति वीर्यबलान्विता ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनष्क्रम्य तद्रूपैश्चण्डिकां ययु यस्य देवस्य यत् रूपं यथा भूषणवाहनं तद्वदेव हि तत्शक्तिर् असुरान् योद्धुमाययौ हंसयुक्त विमानाग्रे साक्षसूत्रकमण्डलुः आयता ब्रह्मण शक्तिर् ब्रह्माणि साभिधीयते माहेश्वरी वृषारूढ़ा त्रिशूलवरधारिणी महाहीवलया प्राप्ता चंद्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यानाम् अंबिका गुहरूपिणी तथैव वैष्णवी शक्तिर् गरुडोपरि संस्थिता शंखचक्र गदार्शांग खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपं या बिभ्रतो हरैः शक्तिसाप्याययौ तत्र वाराहिं बिभ्रति तनुं नारसिंहेन्दुसिंहस्य बिभ्रति सदृशं वपु प्राप्ता तत्र सटाक्षेप
क्षिप्त नक्षत्र संरति वज्रहस्ता तथैवेन्द्रि गजराजोपरि स्थिता प्राप्ता सहस्र नयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिर् ईशानो देवशक्तिभिः हन्यन्तामसुरा शीघ्रं मम प्रीत्याह चण्डिकां ततो देवी शरीरात् तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरित्युग्रा शिवा शतनिनादिनी स चाह धूम्रजटिलम् ईशानम् अपराजिता दूत दूतत्वं गच्छ भगवन् पार्श्वं शुम्भ निशुम्भयो ब्रूहि शुम्भं निशुम्भं च दानवौ दानवौ अतिगर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिता त्रैलोक्यम् इन्द्रो लभतां देवाः सन्तु हविर्भुज यूयं प्रयात पातालं यदि जीवितुमिच्छतः बलावलेपादथ चेत् भवन्तो युद्धकाङ्क्षिण तदा गच्छत तृप्यन्तु मत्शिवा पिशितेन वः यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिन् ततः सा ख्यातिमागता तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातां महासुरा अमर्षा पूरिता जग्मुर्यत्र कात्यायनी स्थिता तत्र प्रथमैवाग्रे शरशक्त्युरुष्टिवृष्टिभिः ववर्षुरुद्धता मर्षास्तां देवीममरारयः सा च तान् प्रहीतान् बाणात् शूलशक्तिपरश्वधान् चिच्छेदलीलयात्मात धनुर्मुक्तैर्महेषुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खट्वाङ्गपोथितांश्चारिन् कुर्वती व्यच्चरत्तदा कमण्डूजलाक्षेप हत वीर्यान् हतौजसः ब्रह्माणि चाकरोत्शत्रुन् येन येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्या झंगान् कौमारी तथा शक्त्यातिकोपना ऐन्द्री कूलीशपातेन शतशो दैत्यदानवा पेतुर्विदारिता पृथिव्यां रुधिरौघ प्रवर्षिणः तुण्ड प्रहार विध्वस्ता दंष्ट्राग्रक्षतवक्षसः वाराहमूर्त्या वाराहमूर्त्यान्यपतं चक्रेण च विदारिता नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंही चचाराजौ नादा पूर्णदिगम्बरा चण्डाट्टहासैरसुराः शिवदूत्य विदूषिता पेतुः पृथिव्यां पतितांस्तांश् चखादाथ सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वा अभ्युपायैर्विविधैर्नेषुर्देवारिसैनिका पलायन् परान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुम् अभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पततस्य शरीरतः समुत्पत्तति मेदिन्यां तत्प्रमाणस्तदासुर युयुधे स गदापाणिर् इन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् कूलिशेनाहतस्याशु बहुशुश्रावशोणितम् समुत्तस्ततो योद्धास्तत्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषा जातः वीर्य बलविक्रमा ते चापि युधस्तत्र पुरुषा रक्तसंभवा समं मातृभिरित्युग्रश्
इत्युग्र शस्त्रपातातिभीषणं पुनश्च वज्रपातेन शतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रितमसुरेश्वरं वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवै सहस्रशो जगद्व्याप्तं तत्र प्रमाणैर्महासुरैः शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्य सर्वा एवाहनत् पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुर तस्या हतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघ स्तेनाशतशोऽसुरा तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तम् आसीत् ततो देवा वयमाजग्मुरुत्तमम् तान् विष्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तरणीं वदनं कुरुम् मत्शस्त्र पात संबुत्तान् रक्तबिन्दुत् महासुरान् रक्तबिन्दु प्रति प्रतिच्छत्वं वक्त्रेण नेन वेगिना भक्षयन्ति चरणे तदुत्पन्नात् महासुरान् एवमेष क्षयं दैत्य क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोपत्स्यन्ति चापरे इत्युक्त्वां तां ततो देवी शूलेनाभिजगानतं मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो असावाजगानाथ गदया तत्र चण्डिकां न चास्या वेदनां चक्रे गदा पातोल्पिकामपि तस्या हतस्य देहात्तु बहु शुस्राव शोणितं यतस्ततस्तत् यतस्ततस्तत् वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता ते स्या मुखे समुद्गता ये स्या रक्तपातान् महासुरा तांश्चखादाथ चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरसिभिरुष्टिभिः जगान रक्तबीजं तं चामुण्डा पीतशोणितं सपपात महीपृष्ठे शस्त्रसङ्गसमाहतः निरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते ततस्ते हर्षमतुलम् अवापुस्त्रीदशा नृप तेषां मातृगणो जातो न नर्ताशृङ्ग मदोद्धतः ओम इति श्रीर्मार्कण्डेय पुराणे सावर्णिके मान्वन्तरे देवी माहात्म्ये रक्तबीजवधो नाम अष्टमोऽध्यायः श्री जगदम्बिकायै चरणार्पणमस्तु। अथ नवमोऽध्यायः ध्यानम् ओम बन्दुककाञ्चननिभं रुचिराक्षमालां पाशां कुशौ च वरदां निजबाहुदण्डे बिभ्राणम् इन्दूशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम दैव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः ऋषिरुवाच चकारकूपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानं महासैन्यं वैलोक्यामर्षमद्वहन् अभ्यधावत् निशुम्भोऽथ मुख्ययासुरसेनया
तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुरा संदृष्टौष्टपुष्टा क्रुद्धा हन्तुं देवीम् उपाययु। आजगाम महावीर्यं शुम्भोऽपि स्वबलैर्वृत निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः युद्धो युद्धं सॉरी ततो युद्धम् अतीवासित् दिव्या शुम्भ निशुम्भयो शरवर्षम् अतीवोग्रं मेघयोरीव वर्षतो चिच्छेदास्ताक्षरांस्ताभ्यां चण्डिकाश्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ शुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्निं सिंहं दिव्या वाहनमुत्तमम् ताडिते वाहने देवी शूरप्रेणासि मुत्तमम् निशुम्भस्यासु चिच्छेद चर्म चाप्यष्ट चन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेप सोऽसुर तामप्यस्य द्विधा चक्रै चक्रेणाभिमुखागताम् कोपाद्मातो निशुम्भोऽथ शूलं जग्राह दानव आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् अविद्याथ गदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तं तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैः अपातयत् भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्ध प्रययौ हन्तुमम्बिकां स रथस्थस्तथा उच्चैर्गृहीत परमायुधै भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः तमायान्तं समालोक्य देवी शङ्खम् अवादयत् जया शब्दं चापि धनुष चकारातीव दुस्सहं पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवध विधायिना ततः सिंहो महानादै त्याजिते महामदै पूरयामास गगनं गां तथैव दिशो दशः ततः ततः काले काली समुत्पत्य गगनं क्ष्मात्मताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिता अट्टाट्टहासमशिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रेषु शुम्भः कोपं परं ययौ दुरात्मस् दृष्टि दुरात्मंस्तिष्ठेति व्याजहाराम्बिका तदा तदा जयेत्यभिहितं दैवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्नि कूटाभा सा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घात निस्वनो घोरो जितवानवनीपते शुम्भमुक्ताक्षरान् देवी शुम्भस्तरहिताक्षरान् चिच्छेद स्वशरैरुग्रैः शतशोथ सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघान तम् तदा स तदा भीहतो भूमौ मूर्छित शतो निपपातः ततो अथो निशुम्भ सम्प्राप्य चेतनामात्तकार्मुक आजघान शरैर्देवीं कालीं केसरिणं तथा पुनश्च कृत्वा बाहूनाम् अयुतं दनुजेश्वरः चक्रायुधेन दितिजच्छादयामास चण्डिकां ततो भगवतीं क्रुद्धां दुर्गा दुर्गातिनाशिनी चिच्छेदतानि चक्राणि श्वसरैषायकांश्च तान् ततो ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत् वै हन्तुं दैत्यसेना समावृतः तस्या पतत एवाशु गदां चिच्छेद चण्डिका खड्गेन शीतधारेण
स च शूलं समाददे शूलहस्तं समायान्तं निशुम्भ ममरार्दनं हृदि विव्याध शूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयात् निःसृतो परः महाबलो महावीर्यः तिष्ठेति पुरुषो वदन् ततः निष्क्रामतो देवी प्रहस्य स्वनवत् ततः शिरसिश्चेद खड्गेन ततो असावपतत् भुवि ततः सिंहश्च चखादुग्रं क्रंष्टाक्षुण्ण शिरोधरान् असुरांस्तांस्तथा काली शिवदूती तथा परान् कौमारी शक्ति निर्भिन्ना केचित् नेषुर्महासुरा ब्रह्माणि मन्त्रपूतेन तोयेना तोयेन तोयेनान्ये निराकृता माहेश्वरी त्रिशूलेन भिन्ना पेतुस्तथा परे वारायी तुण्डघातेन केचित् चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्यादानवा कृता वज्रेण चैन्द्रिहस्ताग्र विमुक्तेन तथा परे केचिद्विनेशुरसुरा केचित् नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः ओम इति श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्यै निशुम्भवधो नाम नवमोऽध्यायः। अथ दशमोऽध्यायः ध्यानम् ओम उत्तप्त हेमरुचिरां रविचन्द्रवह्निर्नेत्रां धनुश्शरयुताङ्कुशपाशशूलं रम्यै भुजैश्च दधति शिवशक्तिरूपां कामेश्वरी हृदि भजामि धृतेन्दुलेखाम् ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसम्मितं हन्यमानं बलं चैव शुम्भ क्रुद्धो ब्रवीत् वचः बलावलेपादुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे याति मानिनि देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुर् एकैर्वासि तदाम्बिका देव्युवाच अहं विभूत्या बहुभिर्इह रूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरौ भव ऋषिरुवाच ततः प्रवृत्ते युद्धं दिव्या शुम्भस्य चोभयो पश्यतां सर्वदेवानाम् असुराणां च दारुणं शरवर्षैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धम् अबुद्भूय सर्वलोकभयङ्करं दिव्यान्यस्त्राणि शतशो मुमुचे यान्यथाम्बिका बभञ्ज तानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरि बभञ्जलिलयैवोग्र हुङ्काराच्चरणादिभिः ततः शरशतैर्देवीम् आच्छादयत सोऽसुर सापि तत्कुपिता देवी धनुश्चिच्छेद चेषुभिः छिन्ने धनुष दैत्येन्द्रस्तथा शक्ति मथा ददे चिच्छेद देवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत्तदा देवीं दैत्यानाम् अधिपेश्वर तस्या पतत एवाशु खड्गं चिच्छेद चण्डिका धनुर्भुक्तैषितैर्बाणैश्चर्म चार्ककरामलम् हताश्वस तदा दैत्यश्चिन्नधन्वा विसारथि जग्राह मुद्गरं घोरम् अंबिका निधनोद्यतः चिच्छेदा पततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् स मुष्टिं पातयामास हृदये दैत्यपुङ्गवः दिव्यास्तं चापि सा देवी तलये
नूरस्य ताडयत् तलप्रहाराभिहतो निपपात महीतले स दैत्यराज सहसा पुनरेव तथोत्थित उत्पत्य स उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधार युयुधे तेन चण्डिका नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परं चक्रतु प्रथमं विसिद्ध मुनि विस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेप धरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिम् उद्यम्य वेगित अभ्यधावत् दुष्टात्मा चंडिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास वित्तत्वा वित्तत्वा शूलेन वक्षसि स गतासु पपातुर्व्यां देवी शुग्र शूलाग्रवीक्षतः चालयं शकलां पृथ्वीं सब्धिद्वीपां सपर्वतान् ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत् स्वास्थ्यम अतीवाप निर्मलं चाभवन्नभः उत्पात मेघा शुल्का ये प्रागा संस्ते समं ययु सरितो मार्गवाहिन्यः तथा संस्तत्पातिते ततो देवगणा सर्वे हर्ष निर्भर मानसा बभुर्निर्हते बभूवुर्निहते निहते तस्मिन् गन्धर्वा ललितं जगुः अवादयंस्तथैवान्ये नन्नुतुश्चाप्सरो गणा बभूव पुण्यास्तथा वाता सुप्रभो बुद्धिवाकर जज्वलुश्चाग्नयः शांता शांता दिग्जनितस्वना ओम इति श्री मार्कंडेय पुराणे सावर्णिके मन्वंतरे देवी महात्म्ये कुंभवधू नाम दशमोऽध्याय श्री जगदम्बिकायै चरणार्पणमस्तु हरि ओम तत्सत् हरि ओम तत्सत् अथ एकादशोऽध्यायः ध्यानम् ओम बालरविद्युतिमिन्दुकिरीटां तुङ्गकूचां नयनत्रययुक्तां स्मेरमुखीं वरदङ्कुशपाशाभितिकरां प्रभजे भुवनेशीम् ॐ ऋषिरुवाच देव्याहते तत्र महासुरेन्द्रे सेन्द्रासुरावनिपुरोगमास्तां कात्यायनीं तुष्टुवुरिष्टलाभाद् विकाशि वक्त्राब्ज विकाशिताशा देवी प्रपन्नाति हरे प्रसीद प्रसीद मातर जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य आधारभूता जगत्तस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयैतत् आप्यायते कृत्स्नमलङ्घ्य वीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्यां विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतु विद्या समस्तास्तव देवि भेदा श्रियः समस्ता सकला जगत्सु त्वयैकया पूरितमम्बयैतत् गाते स्तुति स्तव्यपरा परोक्ति सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुतास्तुतये का वा भवन्तु परमोक्तय सर्वस्य बुद्धिरूपेण तनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमोस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्त्यै नारायणी नमोस्तुते सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते सृष्टि विनाशानां शक्तिभूते सनातिनी गुणाश्रये गुणमये नारायणी नमोस्तुते शरणागत दीनार्थ
परित्राणपरायणे सर्वस्यार्ति हरे देवी नारायणी नमोस्तुते। हंसयुक्त विमानस्थे ब्रह्माणी रूपधारिणि कौशाम्बक्षरिके देवी नारायणी नमोस्तुते। त्रिशूलचन्द्राहिधरे महावृषभ वाहिनी माहेश्वरी स्वरूपेण नारायणी नमोस्तुते। मयूर कुक्कुट वृते महाशक्तिर्धरे नघे कौमारी रूप संस्थाने नारायणी नमोस्तुते। शंख चक्र गदार्शांग गृहीत परमायुधे प्रसीद वैष्णवी रूपे नारायणी नमोस्तुते। गृहीतोग्र महाचक्रे दंष्ट्रोद्धृत वसुंधरे वराहरूपिणी शिवे नारायणी नमोस्तुते। सिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणी नमोस्तुते। किरीटनी महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राण हरे चैन्द्रे नारायणी नमोस्तुते। शिवदूती स्वरूपेण ऋतं दैत्य महाबले घोर रूपे महारावै नारायणी नमोस्तुते। दंष्ट्राकराल वदने शिरोमाला विभूषणे चामुण्डय मंडमथने नारायणी नमोस्तुते। लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टि स्वदे ध्रुवे महारात्रि महाविद्यै नारायणी नमोस्तुते। मेघे सरस्वती वरे पूति बाप्रवितामसि नीयते त्वं प्रसीदेशे नारायणी नमोस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहि देवी दुर्गे देवी नमोस्तुते। एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु न सर्वभीतिभ्य कात्यायनी नमोस्तुते। ज्वालाकरालमत्युग्रम् अशेषासुरसूदनं त्रिशूलं पातु नो भद्रकाली नमोस्तुते। हीनस्ति दैत्य तेजांसि स्वेनाने स्वनेनापूर्य या जगत् सा घंटा पातु नो देवी पापेभ्यो न सुतानिव असुरासृग्वसा पंकज चर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चंडिके त्वां नता वयम् रोगान् शेषान् पहंसि रुष्टा तु कामान् सकलान् अभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितायाश्रयतां प्रयान्ति एतत् कृतं यत् कदनं त्वयाद्य धर्मद्विषां देवी महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपैर्ष्वाद्येषु वाक्येषु च का त्वदन्या मम त्वगर्तेति महान्धकारे विभ्रामयत्येतदतीव विश्वम् रक्षांसि यत्रोग्रविशाश्वनागा यत्रारयो दस्युबलानि यत्र दावानलो यत्र तथाब्धि मध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरि त्वं परिपासि विश्वम् विश्वात्मिका धारयसीति विश्वम् विश्वेश्ववन्द्या प्रवति प्रभन्ति भवति भवन्ति विश्वाश्रया ये त्वयि भक्ति नम्रा देवी प्रसीद परिपालय नोरिभीतेर् नित्यं यथा सूरवधा दधुनैव सद्य पापानि सर्वजगतां प्रशमं नयाशु उत्पातपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसीदत्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासिनामिड्ये लोकानां वरदा भव देव्योवाच वरदाहं सुरगणा वरं यन्मनसेच्छथ तं ऋणध्वं प्रयच्छामि जगताम् उपकारकं देवा ऊचु
सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनं। देव्युवाच वैवस्वन्तरे प्राप्ते अष्टाविंशतितमे युगे शुम्भो निशुम्भश्चैवान्यात् शुम्भ निशुम्भो शुम्भो निशुम्भश्चैवान्यान् चैवात् चैवान्यावत् पत्स्यते महासुरो। नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी। पुनरप्यति रौद्रेण रूपेण पृथ्वीतले अवतीर्य हनिष्यामि वैप्रचित्तांस्तु दानवान्। भक्षयन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरान्। रक्तादन्ता भविष्यन्ति दार्मी कुसुमोपमा। ततो मां देवता स्वर्गे मर्त्यलोके च मानवा स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकां। भूयश्च शतवार्षिक्याम् अनावृष्ट्यामनम्भसे मुनिभिः संस्तुता भूमौ योनिजा। ततः शतेन नेत्राणां निरक्षिष्यामि यन्मुनिन् कीर्तयष्यन्ति मनुजा शताक्षीम् इति मां ततः। ततोऽहम् अखिलं लोकम् आत्मदेह समुद्भवे वरिष्यामि सुराशाकैः आवृष्टे प्राणधारकैः। शाकम्भरीति विख्याति तदा यास्याम्यहं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यं महासुरं। दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति। पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भव भक्षयिष्यामि मुनीनां त्राणकारणात्। तदा मां मुनयः सर्वे स्तुष्यन्त्यानम्रमूर्तयः। भीमादेवीति विख्यातं तन्मे नाम भविष्यति। यदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं रामरं रूपं कृत्वा संख्ये यषट्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरम्। भ्रामरीति च मां लोकास्तदा स्तुष्यन्ति सर्वतः। इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्याम्यरि संशयम्। ओम इति श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्या स्तुतिर्नामैकादशोऽध्यायः। श्री जगदम्बिकायै चरणार्पणमस्तु। हरि ओम तत्सत् हरि ओम तत्सत्। अथ द्वादशोऽध्यायः। ओम विद्युद्दाम समप्रभां मृगपति स्कन्धस्थितां भीषणा कन्याभिः करवालकेट विलसत् हस्ताभिरासेविताम्। हस्तैश्चक्रगदासिकेट विशिखां शापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ओम देव्योवाच एभिस्तवैश्च मां नित्यं स्तुष्यते यः समाहितः सम तस्याहं सकलां बाधां नाशयिष्याम्यसंशयम्। मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वत् वदं शुम्भ निशुम्भयो। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम्। न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चापदः भविष्यन्ति न दारिद्र्यं न चैवेष्टवियोजनं। शत्रुतो न भयं तस्य तस्युतो वानराजतः न शस्त्रानलतो यौघात् कदाचित् संभविष्यति। तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितै श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत्। उपसर्गाणि शेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयेन्मम। यत्रैतत् पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमुक्ष्यामि सानिध्यं तत्र मे स्थितं। बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं ममैतच्चरितं
उच्चार्यं श्राव्यमेव च जानता अजानता वापि बलिपूजां तथा कृतां प्रतीच्छाश् प्रति प्रतीतिच्छास्याम्यहं प्रीत्या वह्निहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतत् माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वा बाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतत् माहात्म्यं तथा चोत्पत्तयः शुभा पराक्रमं च युद्धेषु जायते निर्भयः पुमान् रिपवः संशयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वतां शान्ति कर्मणि सर्वत्र तथा दुःस्वप्न दर्शने ग्रह पीडासु चोग्रासु माहात्म्यं शृणुयान् मम उपसर्गा शमं यान्ति ग्रह पीडाश्च दारुणा दुःस्वप्नं च नृभिर्दृष्टं सुस्वप्नम् उपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नृणां मैत्रीकरणमुत्तमं दुर्वृत्तानाम् अशेषाणां बलहानिकरं परं रक्षो भूतपिशाचानां पठनादेव नाशनं सर्वं ममैतत् माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घ्यधूपैश्च दन्तदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिमैर्क्रियते सास्मिन् सुकृत् सुचरिते श्रुते कृतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणं तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते युष्माभिस्तुतयो याश्च याश्च ब्रह्मर्षि कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वा शून्यै गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा आधूर्णितो वा वातेन स्थितपोते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे भ्रूषदारुणे सर्वाबाधासु घोरासु वेदनाभ्यर्दितोऽपि वा स्मरन्ममैतच्चरितं नरो मुच्यते सङ्कटात् मम प्रभावात् सिंहाद्या दस्यवो वैरिणस्तथा दुरादेव पलायन्ते स्मरतश्चरितं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयतः तेऽपि देवा निरातङ्का स्वाधिकारान् यथा पुरा यज्ञभागभुज सर्वे चक्रुर्विनिहतारयः दैत्याश्च दिव्या निहते शुम्भे देवरिपौ युधिः जगद्विध्वंसिनी तस्मिन् महोग्रे अतुलविक्रमे निशुम्भे च महावीर्ये शेषा पातालमाययु एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनं तदैतत् मोह्यते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टारुद्धिं प्रयच्छति व्याप्तं तैतत् सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा अलक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिं धर्मे गतिं शुभाम् ओम इति श्री मार्कंडेय पुराणे सावर्णिके मन्वंतरे देवी महात्म्ये
फलस्तुतिर्नाम द्वादशोऽध्यायः। अथ त्रयोदशोऽध्यायः। ध्यानम्। ॐ बालार्कमण्डालाभासां चतुर्बाहुं त्रिलोचनां भाषां कुशवराभितिर्धारयन्तीं शिवां भजे। ॐ ऋषिरुवाच ईकते एतत्ते कथितं भूप देवी माहात्म्यमुत्तमम्। एवं प्रभावा सा देवी ययेदं धार्यते जगत्। विद्या तथैव क्रियते भगवद्विष्णुमायया। त्वया त्वमेष वैश्यश्च तथैवान्यै विवेकिनः। मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे। तामुपैहि महाराज शरणं परमेश्वरीम्। आराधिता सैव नृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः च नराधिपः प्रणिपत्य महाभागं तं ऋषिं संशितव्रतं। निर्विण्णोति ममत्वेन राज्यापहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने। सन्दर्शनार्थमम्बाया नदीपूलिनः संस्थितः स च वैश्यस्तप तेपे दैवी सुक्तं परं जपन्। तौ तस्मिन् पुलिने दिव्या कृत्वा मूर्तिं महीमयीम् अर्हणा चक्रुस्तस्या पुष्पधूपाग्नितर्पणे। निराहारो तन्मनस्कौ समाहितौ ददस्तुस्तौ बलिं चैव निजगात्रा शुश्रुगुक्षितम्। एवं समाराधयतो स्त्री वीर्वर्षे यातात्मनो परितुष्टा जगद्धात्री। प्रत्यक्षं प्राह चण्डिका दिव्युवाच यत् प्रार्थयते त्वया भूप त्वया च कुलनन्दन मत्स्तत् मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत्। मार्कण्डेय उवाच ततो वव्रे नृपो राज्यम् अविभ्रंशन्य जन्मनि तत्रैव च निजं राज्यं हतः शत्रुं बलात्। सोऽपि वैश्यस्ततो ज्ञानं वव्रे निर्विण्णमानस ममैत्यहमिति प्राज्ञ सङ्गविच्युतिकारकम्। दिव्युवाच स्वल्पैरहोभिर्नृपते स्वं राज्यं प्राप्स्यते भवान्। हत्वा रिपुनस्खलितं तव तत्र भविष्यति। मृतश्च भूय सम्प्राप्य जन्मदेवाविवस्वतः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति। वैश्यवर्य त्वया यश्च वरोस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलिषितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता। एवं दिव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः। एवं दिव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभ सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः। क्लीं ओम। इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये सुरथवैश्यो वर प्रदानं नाम त्रयोदशोऽध्यायः। श्री जगदम्बिकायै चरणार्पणमस्तु। हरि ओम तत्सत्। हरि ओम तत्सत्। હવે બહુ વાર નથી. સો હેવ અ પેશન્ટ. ઓકે, હજુ અડધો કલાક લાગશે પણ અંતે વધારે નહીં થાય. Thank you. વાંધો નહીં. ઓકે. બરાબર. વિનિર્યોગ श्री गणपतिर्जयति। ओम अस्य निर्वाण मंत्रस्य विष्णु ब्रह्म विष्णु रुद्रा ऋषयः गायत्री उष्णिक अनुष्टुप छंदांसि श्री महाकाली महालक्ष्मी महासरस्वत्यो देवताः ऐं बीजं ह्रीं शक्तिः क्लीं कीलकं श्री महाकाली महालक्ष्मी महासरस्वती प्रीति अर्थे जपे विनियोग। હવે ઋષ્યાદि ન્યાસ કરતા નથી, કરન્યાસ। ओम ऐं अंगुष्ठाभ्याम नमः ह्रीं तर्जनीभ्याम नमः
क्लीं मध्यमाभ्यां नमः। ओम चामुंडायै अनामिकाभ्यां नमः। ओम विच्चै कनिष्ठिकाभ्यां नमः। ओम ऐं ह्रीं क्लीं चामुंडाय विच्चै करतल करपृष्ठाभ्यां नमः। हृदयादि न्यास। ओम ऐं हृदयाय नमः। ओम ह्रीं शिरसे स्वाहा। ओम क्लीं शिखायै वौषट्। ओम चामुंडायै कवचाय हुम्। ओम विच्चै नेत्रत्रयाय वौषट्। ओम ऐं ह्रीं क्लीं चामुंडाय विच्चै अस्त्राय फट्। अक्षर न्यास करवाना નથી, दिग्न्यास। ओम ऐं प्राच्यै नमः। ओम ऐं आग्नेयै नमः। ओम ह्रीं दक्षिणाय नमः। ओम ह्रीं नैऋत्यै नमः। ओम क्लीं प्रतीच्यै नमः। ओम क्लीं वायव्यै नमः। ओम चामुंड्यै उदिच्यै नमः। ओम चामुंडाय ऐशान्यै नमः। ओम ऐं ह्रीं क्लीं चामुंडाय विच्चै ऊर्ध्वाय नमः। ओम ऐं ह्रीं क्लीं चामुंडाय विच्चै भूम्यै नमः। खड्गं चक्रगदेषु चाप परिघात् शूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करे स्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्म द्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपितैः हरौ कमलजौ हन्तुं मधुं कैटभम् अक्षस्रक् परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्म जलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्ते प्रसन्नाननां सैवे सैरिभमर्दिनीमिह स्मः लक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुशलै चक्रं धनुः सायकम् हस्ताब्जैर्दधतीं धनान्तविलसत् शीतांशुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगताम् आधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुंभादिदैत्यार्दिनीं। तो હવે એક માળા કરવાની છે। આપણે જે મંત્ર પહેલા કર્યો તો એ જ કરવાનો છે। ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चै। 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 ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चै।
ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चै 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 ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चै 185 માં પાન ઉપર શ્લોક પહેલો જે છે તે વાંચવાનો છે. ગુહ્યાતિ ગુહ્ય ગોપ્તૃત્વમ ગૃહાણાસ્મત્કૃતમ જપમ સિદ્ધિર્ભવતુ મે દેવી તત્પ્રસાદાત મહેશ્વરી. તો આપણે આ મંત્ર વડે જે જપ કર્યા હતા એ એમને સમર્પણ કર્યા. કરન્યાસ ओम ह्रीं अंगुष्ठाभ्याम नमः ओम चम तर्जनीभ्याम नमः ओम डीं मध्यमाभ्याम नमः ओम काम अनामिकाभ्याम नमः ओम यैं कनिष्ठिकाभ्याम नमः ओम ह्रीं चंडिकाये करतल करपुष्टाभ्याम नमः ओम हृदयादिन्यास ओम खड्गिनी शूर्णी घोरा गदिनी चक्रिणी तथा शंखिनी चापिनी बाण भुषिंडी परिधायुधा ओम हृदयाय नमः ओम शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घंटास्वनेन न पाहि चापज्यानि स्वनेन च ओम शिरसे स्वाहा ओम प्राच्यां रक्ष प्रतीच्यां च चंडिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां ऐश्वरी ओम शिखायै भविष्यत् ओम सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थ गौराणि तै रक्षास्मां तथा भुवम् ओम कवचाय हुम ओम खड्गशूलगदादीनि यानि चास्त्राणि तैम्बिके करपल्लव संगीनि तैरस्मान् रक्ष सर्वतः ओम नेत्रत्रयाय वौषट् ओम सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्राहिनो देवी दुर्गे देवी नमोस्तुते अस्राय फट् ओम विद्युद्धाम समप्रभां मृगपति स्कंदस्थितां भीषणा कन्याभिः करबालखेट विलसत् हस्ताभिरासेवितां हस्तैश्चक्रगदाशिखेट विशिखां चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे. હવે આ ઋગ્વેદોક્ત સૂક્ત દેવી સૂક્ત છે એ વાંચવાનું નથી. એના પછી તરત જ તંત્રોક્ત છે પેજ નંબર 189 ઉપર છે જુઓ. अथ तंत्रोक्त देवी सूक्तम नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणता स्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृत्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्ये भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै
ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै दिव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृत्स्नम् एतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरैर्पूर्वमभीष्टसंशयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा न शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः या साम्प्रतं चौद्धत दैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति न सर्वापदो भक्ति विनम्र मूर्तभिः जय सियाराम હવે ત્રણ રહસ્યના પાઠ કરો ત્રણ અધ્યાય છે અને પછી પૂર્ણાહુતિ થશે અથ પ્રાધાનિક રહસ્યમ ઓમ अस्य श्री सप्तशती रहस्य त्रयस्य नारायण ऋषिः अनुष्टुप छन्दः श्री महाकाली महालक्ष्मी महासरस्वत्यो देवताः यथोक्त फलवाप्त्यर्थं जपे विनियोग राजो उवाच भगवन्नवतारामे चण्डिकायास्त्वयोदिता एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि आराध्यं यन्मया दिव्या स्वरूपं येन च द्विज विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे ऋषिरुवाच इदं रहस्यं परमम् अनाख्येयं प्रचक्षते भक्तोऽसीति न मे किञ्चित् तत्वा वाच्यं नराधिपः सर्वास्याद्या महालक्ष्मी श्रीगुणा परमेश्वरी
लक्ष्य स्वरूपा सा व्याप्य तृष्णं व्यवस्थिता मातुलुंगं गदाखेटं पानपात्रं च बिभ्रति नागं लिंगं च योनिं च बिभ्रतिं नूपधर्मणि नृपमूर्धनि तप्त कांचन वर्णाभा तप्त कांचन भूषणा शून्यं तदखिलं स्वेन पूरयामास तेजसा शून्यं तदखिलं लोकं विलोक्य परमेश्वरी बभार परमं रूपं तमसा केवलेन हि सा भिन्नाञ्जन शङ्काशा द्रष्टाङ्कित वरानना विश्वाललोचना नारी बभूव तनु मध्यमा खड्गपात्र शिरः खड्गपात्र शिरः खेटैर् अलङ्कृत चतुर्भुजा कबन्धहारं शिरसा बिभ्राणा हि शिरस्रजं सा प्रोवाच महालक्ष्मीं तामसी प्रमदोत्तमा नाम कर्म च मे मातर् देहि तुभ्यं नमो नमः तां प्रोवाच महालक्ष्मीस्तामसीं प्रमदोत्तमाम् ददामि तव नामानि ददामि तव नामानि यानि कर्माणि यानि ते सीताराम सीताराम ददामि तव नामानि यानि कर्माणि तानि ते महामाया महाकाली महामारी महामाया महाकाली महामारी क्षुधा तृषा निद्रा तृष्णा चैकवीरा कालरात्रि दुरत्यया इमानि तव नामानि प्रतिपाद्यानि कर्मभिः एभि कर्माणि ते ज्ञात्वा योधिते यो सोष्णुते सुखं तामित्युक्त्वा महालक्ष्मी स्वरूपं परं नृप सत्वाख्येनातिशुद्धेन गुणेनेन्दुप्रभं ददौ अक्षमालाङ्कुशधरा वीणा पुस्तकधारिणी सा बभूव वरा नारी नामान्यस्यै च सा ददौ महाविद्या महावाणी भारती वाक् सरस्वती आर्या ब्राह्मी कामधेनु वेदगर्भा च धीश्वरी अथोवाच महालक्ष्मीर्महाकाली सरस्वतीं युवां जनयतां देव्यौ मिथुने स्वानुरूपतः इत्युक्त्वा ते महालक्ष्मी ससर्ज मिथुनस्वयं हिरण्यगर्भौ रुचिरौ स्त्रीपुंसो कमलासनौ ब्रह्मन् विधे विरञ्चैति धारयित्याह तं नरं श्रीपद्मे कमले लक्ष्मी इत्याह माता च तां श्रियं महाकाली भारती च मिथुने सृज्रत सह एतयोरपि रूपाणि नामानि च वदामि ते नीलकण्ठं रक्तबाहुं श्वेतांगं चंद्रशेखरं जनयामास पुरुषं महाकाली सीतां स्त्रियं स रुद्रशंकरं स्थाणु कर्पदी च त्रिलोचनः त्रैविद्या कामधेनु शास्त्री भाषाक्षरास्वरा सरस्वती श्रियं गौरीं कृष्णं च पुरुषं नृप जनयामास नामानि तयोरपि वदामि ते विष्णु कृष्णो ऋषिकेशो वासुदेवो जनार्दन उमा गौरी सती चंडी सुंदरी सुभगा शिवा एवं युवतयः सद्य पुरुषत्वं प्रपेदिरे चक्षुष्मन्तो नुपश्यन्ति नेतरे अतद्विदो जना ब्रह्मणे प्रददौ पत्नीं महालक्ष्मीर्नुपत्रयीं रुद्राय गौरीं वरदां वासुदेवाय च श्रियं स्वरया सह विसम्भूय विरिञ्चो अण्डमजीन अमजीजनत् बिभेद भगवान् रुद्रस्तद्गौर्या सह वीर्यवान् अण्डमध्ये प्रधानादि कार्यजातं बुद् नृप महाभूतात्मकं सर्वं जगत्स्थावर जंगमम् उपोषपालयामास तल्लक्ष्म्या सह केशव संजहार जगत्सर्वं सह गौर्या महेश्वरः महालक्ष्मीर्महाराज सर्वसत्वमैश्वरी निराकारा च साकार सैव नानाभिधानभृत् नामान्तरे निरूप्यैषा नाम्ना नान्येन केनचित् ओम इति प्राधानिकं रहस्यं संपूर्णम् એના પછી તરત વૈકૃતિક રહસ્યમ છે જુઓ આ મેં મૂક્યું છે अथम वैकृतिकं रहस्यम् ऋषिरुवाच ओम त्रिगुणां तामसी देवीं सात्विकी या त्रिधोदिता
सा शर्वा चंडिका दुर्गा भद्रा भगवतीर्यते योग निद्रा हरैरुक्ता महाकाली तमो गुणा मधुकैटभनाशार्थं यां तुष्टावाम्बुजस या यां तुष्टावाम्बुजासन 199 दशवक्त्रा दशभुजा दशपादांजन प्रभा विशालया राजमाना त्रिशत लोचनमालया स्फुरत् स्फुरत् दशन्द्रष्ट्रासा भीमरूपा भीमरूपा अपि भूमिप रूप सौभाग्य कांतीनां सा प्रतिष्ठा महाश्रियः खड्गबाण गदाशूल चक्र शंख भूषुण्डिभृत् परिघं कार्मुकं शीर्षं निश्च्योत निश्च्योतत् रुधिरं दधौ एषा सा वैष्णवी माया महाकाली दुरत्यया आराधिता वशीकुर्यात् पूजा कर्तुश्चराचरम् सर्वदेव शरीरेभ्यो याविर्भूतामित प्रभा त्रिगुणा सा महालक्ष्मी साक्षात् महिषमर्दिनी श्वेतानना नीलभुजा सुश्वेतस्तन मंडला रक्तमध्या रक्तपादा नीलजंगोरुन्मदा सुचित्र जगना चित्र माल्यांबर विभूषणा चित्रानुलेपना कांति रूप सौभाग्यशालिनी अष्टादश भुजा पूज्या सा सहस्रभुजा सती आयुधान्यत्र वक्ष्यन्ते दक्षिणाद करक्रमात् अक्षमाला च कमलं बाणोऽसि कुलिशं गदा चक्रं त्रिशूलं परशु शंखो घंटा च पाशकः शक्तिर्दण्डश्चर्म चापं पानपात्रं कमण्डलु अलंकृत भुजामयी आभिरायुधै कमलासनां सर्वदेवमयीमीशां महालक्ष्मीमिमां नृप पूजयेत् सर्वलोकानां सर्वदेवानां प्रभुर्भवेत् गौरी देहात्स समुद्भूता या सत्वैक गुणाश्रया साक्षात् सरस्वती प्रोक्ता शुंभासुर निबर्हणि दधौ चाष्टभुजा बाणं बाणमुसले शूलचक्रभृत् शंखं घंटां लांगलं च कार्मुकं वसुधाधिप एषा संपूजिता भक्त्या सर्वज्ञत्वं प्रयच्छति ऋषुम्भमथिनी देवी शुंभासुर निबर्हणि इत्युक्तानि स्वरूपाणि मूर्तीनां तव पार्थिव उपासनं जगन्मातु पृथग्गासां निशामय महालक्ष्मीर्यदा पूज्या महाकाली सरस्वती दक्षिणोत्तरयो पूज्ये पृष्ठतो मिथुनत्रयं विरंची स्वरया मध्ये रुद्रो गौर्या च दक्षिणे वामे लक्ष्म्या ऋषिकेश पुरतो देवतात्रयम् अष्टादशभुजा मध्ये वामे चास्या दशानना दक्षिणेष्टभुजा लक्ष्मीर्महतीति समर्चयेत् अष्टादशभुजा चैषा यदा पूज्या नराधिप दशानना चाष्टभुजा दक्षिणोत्तरयोस्तदा कालमृत्यु च संपूज्यो सर्वारिष्ट प्रशान्तये यदा चाष्टभुजा पूज्या शुंभासुर निबर्हणि नवास्या शक्तयस्पूज्यास्तदा रुद्र विनायकौ नमो देव्या इति स्तोत्रैर् महालक्ष्मीं समर्चयेत् अवतारत्रयार्चायां स्तोत्र मंत्रास्तदाश्रया अष्टादशभुजा चैषा पूज्या महिषमर्दिनी महालक्ष्मीर्महाकाली सैव प्रोक्ता सरस्वती ईश्वरी पाप पुण्यानां सर्वलोक महेश्वरी महिषान्तकरी येन पूजिता स जगत्प्रभु पूजयेत् जगतां धात्रीं चंडिकां भक्तवत्सलाम् अर्ध्यादिभिरलङ्कारै गन्धपुष्पैस्तथा क्षतै धूपैर्दीपैश्च नैवेद्यैर्नानाभक्ष्य समन्विते
હવે જે શ્લોક છે એ બોલવાનો નથી. 28મો આ પ્રણામ છે ને ત્યાંથી બોલવાનું છે. પ્રણામ આચમનીયેન ચંદનેન સુગંધિના सकर्पूरैश्च ताम्बूलैर् भक्तिभाव समन्विते वामभागे अग्रतो देव्यास् छिन्न शीर्ष महासुरं पूजयेन्महिषं येन प्राप्तं सायुज्यमीशया दक्षिणे पुरतः सिंहं समग्रं धर्ममीश्वरं वाहनं पूजयेत् देव्या द्रुतं येन चराचरं कुर्याच्च स्तवनं धीमांस्तस्या एकाग्रमानसः तथा कृताञ्जलिर्भूत्वा स्तुभितचरितैरिमे एकेन वा मध्यमेन नैकेनेतरयोरिह चरितार्धं तु न जपेत् जपच्छिद्रम् अवाप्नुयात् प्रदक्षिणात् नमस्कारान् कृत्वा मूर्ध्निं कृताञ्जलि क्षमापयेत् जगद्धात्रीं मुहुर्मुहुर्पतन्द्रितः प्रतिश्लोकं च जुह्यात् पायसं तिलस्पर्पिषा जुह्यात् स्तोत्रमन्त्रेर्वा चण्डिकायै शुभं हवि भूयो नाम पदैर्देवे देवीं पूजयेत् सुसमाहितः प्रयतः प्राञ्जलि प्रव प्रणम्यारोप्य चात्मनि सुचिरं भावयेत् ईशां चण्डिकां तन्मयो भवेत् एवं यः पूजयेत् भक्त्या प्रत्यहं परमेश्वरीं भुक्त्वा भोगान् यथा कामं देवी सायुज्यमाप्नुयात् यो न पूज्यते नित्यं चण्डिकां भक्तवत्सलां भस्मीकृतास्य पुण्यानि निर्देहत् परमेश्वरी तस्मात् पूजय भूपाल सर्वलोकमहेश्वरीं यथोक्तेन विधानेन चण्डिकां सुखमाप्स्यसि इति वैकृतिकं रहस्यं सम्पूर्णं श्री जगदम्बिकायै चरणार्पणमस्तु. अथ मूर्तिरहस्यं ऋषिरुवाच ओम नंदा भगवती नाम या भविष्यति नंदजा स्तुता सा पूजिता भक्त्या वशीकुर्यात् जगत्त्रयम् कनकोत्तम कांति सासु कांति कनकांबरा देवी कनकवर्णाभा कनकोत्तम भूषणा कमलांकुश पाशाब्जैर् अलंकृत चतुर्भुजा इंदिरा कमला लक्ष्मी शास्त्री रुकमांबुजासना या रक्तदंतिका नाम देवी प्रोक्ता मया नघ तस्या स्वरूपं वक्ष्यामि शृणु सर्वभयापहम् रक्तांबरा रक्तवर्णा रक्त सर्वांग भूषणा रक्तायुधा रक्तनेत्रा रक्तकेशातिभीषणा रक्त तीक्ष्ण नखा रक्त दशना रक्तदंतिका पतिं नारिवानुरक्ता देवीं भक्तं भजेत् जनम् वसुधैव विशाला सा सुमेरु युगलस्तनी दीर्घो लंबावती स्थूलौ तावतीव मनोहरौ कर्कशावती कांतौ तौ सर्वानंद पयोनिधि भक्तान् सम्पाययेत् देवी सर्वकाम दुधौ स्तनौ खड्गं पात्रं च मुसलं लांगलं च बिभर्तिं सा आख्याता रक्तचामुण्डा देवी योगेश्वरी च अनया व्याप्तमखिलं जगत्स्थावर जंगमम् इमां यः पूज्येत् भक्त्या स व्याप्नोति चराचरम् भुक्त्वा भोगान् यथा कामं देवी सायुज्यमाप्नुयात् अदिते य इमं नित्यं रक्तदन्त्या वपुस्तवं तं सा परिचरेत् देवी अतिं प्रियमिवाङ्गना शाकंभरी नीलवर्णा नीलोत्पल विलोचना गंभीरनाभि श्रीवल्ली वली विभूषित तनूदरी
सुकर्कश समुत्तुंग वृत्तपीन घनस्तनी मुष्टिं शीली मुखापूर्णं कमलं कमलालया पुष्प पल्लव मूलादि फलाढ्यं शाकसञ्चयं काम्यानन्तर सैर्युक्तं क्षुत्रुन्मृत्युभयापहं कार्मुकं स्फुरत्कान्ति बिभ्रति परमेश्वरी शाकंभरी शताक्षी सा सैव दुर्गा प्रकीर्तिता विशोका दुष्टदमनी शमनी दुरितापदां उमा गौरी सती चंडी कालिका सा च पार्वती शाकंभरी स्तुवन्ध्यायन् जपन् सम्पूज्यन् नमन् अक्षयन्मश्नुते शीघ्रम् अन्नपानामृतं फलम् भीमापि नीलवर्णा सा दंष्ट्रादशनभासुरा विशाललोचना नारी वृत्तपीनपयोदरा चंद्रहासं च डमरुं शिरपात्रं च बिभ्रति एकवीरा कालरात्रि सैवोक्ता कामदास्तुता तेजोमण्डल दुर्धर्षा भ्रामरी चित्रकान्तिभृत् चित्रानुलेपना देवी चित्राभरणभूषिता चित्रभ्रमरपाणी सा महामारीति गीयते इत्येता मूर्तयो दिव्या याख्याता वसुधाधिप जगन्मातुश्चण्डिकायाः कीर्तिता कामधेनवः इदं रहस्यं परमं न वाच्यं कस्यचित् त्वया व्याख्यानं दिव्यमूर्तीनाम् अभीष्टफलदायकं तस्मात् सर्वप्रयत्नेन देवीं जप निरन्तरं सप्तजन्मार्जिते घोरे ब्रह्महत्या समैरपि पाठमात्रेण मन्त्राणाम् उच्यते सर्वकिल्बिषैः देव्या ध्यानं मयाख्यातं गुह्यात् गुह्यतरं महत् तस्मात् सर्वप्रयत्नेन सर्वकामफलप्रदम् एतस्यास्त्वं प्रसादेन सर्वमान्यो भविष्यसि सर्वरूपमयी देवीं सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां तां नमामिं परमेश्वरीं कीर्तिमूर्तिरहस्यं સંપૂર્ણમ। હવે ક્ષમા પ્રાર્થના કરવાની છે, તરત જ પાછળ છે अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयम् इति मत्वा क्षमस्व परमेश्वरि आवाहनं न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरि मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरि यत् पूजितं मया देवी परिपूर्णं तदस्तु मे अपराध शतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुरा सापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके इदानीमनुकम्प्योऽहं यथेच्छसि तथा कुरु अज्ञानात् विस्मृतेर्भ्रान्त्या न्यूनम् अधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरी जगन्मात सच्चिदानंद विग्रहे गृहाणाचामिमां कृत्या प्रसीद परमेश्वरी गुह्याति गुह्य गोप्तृत्वं गृहाणास्मकृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी। इति श्री दुर्गार्पणमस्तु। हरि ओम तत्सत, हरि ओम तत्सत, हरि ओम तत्सत। तो હવે પેલો 7મા પેજ ઉપર જે છે એ દેવી સ્તવન ફરી કરવાનું છે। હું 7મા પેજ ઉપર જઉં છું, પેજ નંબર 7। Okay. I hope you got it. બધાને મળ્યું? अथ सप्तश्लोकी दुर्गा शिव उवाच देवी त्वं भक्तसुलभे सर्वकार्यविदायिनी कलौ हि कार्यसिद्ध्यर्थम् उपाय ब्रूहि यत्नतः
देव्युवाच शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्ट साधनं मया तवैव स्नेहेनाप्यम्बास्तुति प्रकाश्यते। ओम अस्य श्री दुर्गा सप्तश्लोकी स्तोत्र मंत्रस्य नारायण ऋषिः अनुष्टुप् छन्दः श्री महाकाली महालक्ष्मी महासरस्वत्यो देवताः श्री दुर्गा प्रीति अर्थम सप्तश्लोकी दुर्गा पाठे विनियोग। ओम ज्ञानिनाम् अपि चेतांसि देवी भगवती सा बलादाकृष्य मोहाय महामाया प्रयच्छति। दुर्गे स्मृता हरसि वितिमशेष जंतो स्वस्ते स्मृता मतिम अतीव शुभां ददासि। दारिद्र दुःख भयहारिणिका त्वदन्या सर्वोपकार करणाय स्दार्द्र चित्ता सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। शरणागत दीनार्थ परित्राण परायणे सर्वस्यार्ति हरे देवी नारायणी नमोस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमोस्तुते। रोगान शेषान पहंसि तुष्टा रुष्टा तु कामान् सकलान् भीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रितायाश्रयतां प्रयान्ति। सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यम् अस्मद्वैरि विनाशनम् इति श्री सप्तश्लोकी दुर्गा संपूर्ण श्री सांब सदा श्री जगदम्बिकायै चरणार्पणमस्तु। हरि ओम तत्सत हरि ओम तत्सत हरि ओम तत्सत हरि ओम तत्सत। હવે છેક પાછળ ઓલમોસ્ટ ઓલ ધ વે એન્ડ એક જગ્યાએ હું તમને કહું પેજ નંબર જસ્ટ હા ના ક્ષમાપન પછી આપણે જે વાંચ્યું હતું ને આ બધા પછી એક છેલ્લે એક 32 નામ છે દુર્ગાના જો આ મેં કાઢ્યું છે પેજ નંબર 224. Can you find 224? ત્યાં મળ્યું. એ વાંચવાનું છે. દુર્ગા દુર્ગાતિ શમની दुर्गा पद विनिवारिणी दुर्गमच्छेदनी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोद्धारिणी दुर्गनिहंत्री दुर्गमापहा दुर्गमज्ञानदा दुर्गदैत्यलोकदवानला दुर्गमा दुर्गमालोका दुर्गमात्मस्वरूपिणी दुर्गमार्गप्रदा दुर्गमविद्या दुर्गमाश्रिता दुर्गमज्ञान संस्थानां दुर्गमध्यानभासिनी दुर्गमोहा दुर्गमगा दुर्गमार्थ स्वरूपिणी दुर्गमासुर संहंत्री दुर्गमायुधधारिणी दुर्गमांगी दुर्गमता दुर्गम्या दुर्गमेश्वरी दुर्गभीमा दुर्गभामा दुर्गभा दुर्गधारिणी नामावली मीमां यस्तु दुर्गाया मम मानव पठेत सर्व भयान मुक्तो भविष्यति न संशयः। तो અહીંયા આગળ ચંડી પાઠ પૂરો થયો અને હવે પ્રતિમા આંટી જે છે એ આરતી કરશે આરતી ગાશે એમને જય આદ્યા શક્તિ આવડે છે સારી એટલે એ ગાશે ત્યાં સુધી પણ એક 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 જ મિનિટ ઓનલી 1 મિનિટ હું એક સંકીર્તન થોડુંક કરી ભલે. એક જ મિનિટનું જય શ્રી जय जगदम्बे सीते राधे जय दुर्गे देवी नमो नमः। जय जगदम्बे सीते राधे जय दुर्गे देवी नमो नमः। जय जगदम्बे सीते राधे जय दुर्गे देवी नमो नमः। जय जगदम्बे सीते राधे जय दुर्गे देवी नमो नमः। जय जगदम्बे सीते राधे जय दुर्गे देवी नमो नमः। जय जगदम्बे सीते राधे
जय दुर्गे देवी नमो नमः। जय जगदम्बे सीते राधे। जय दुर्गे देवी नमो नमः। तो प्रतिमा आंटी હવે આરતી ગાશે. સીતારામ. તમારું માઇક બંધ છે. ઓકે શરૂ. સીતારામ સીતારામ સીતારામ. સંભળાતું નથી. હા, હવે સંભળાયું? યા પણ તમારો ના અવાજ ના આવતો ના, નથી સંભળાતું. ઓકે. ઓમ જય જગદીશ ઓમ જય રાજા અહીંયા અખંડ બ્રહ્માંડ વિચારે અખંડ બ્રહ્માંડ વિચારે પરમે પંડિત ઓમ વિદ્યા વેય સ્વરૂપ શિવ શક્તિ જાણ મા શિવ શક્તિ જાણ ब्रह्मा गणपति गावो ब्रह्मा गणपति गावो गावो ब्रह्मा ओम जयो जयो मातृक्रिया त्रण स्वरूप त्रिपुरमा बेटा मातृपुरमा बेटा प्रयासति तरवेणि प्रयासति तरवेणि तरवे ओम जयो जयो चतुरा महालक्ष्मी सत्यराचार्य